सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। भक्तस्य प्रेम। हजरत निजामुद्दीन औलिया इत्यस्य भक्तः आसीत् अमीर् खुसरः। सः आसीत् दयालुः धनिकः च। कदाचित् हजरत निजामुद्दीन समीपम् आगत्य कश्चन निर्धनः अवदत्, स्वामिन्, मम कन्यायाः विवाहः निश्चितः अस्ति। यदि भवान् मम किमपि साहाय्यं कुर्यात् तर्हि अहं कृतार्थः भविष्यामि इति। तदा हजरतः अवदत्, भवते दातुम् अद्य मम समीपे किमपि नास्ति। भवान् श्वः आगच्छतु, तदभ्यन्तरे अहं सहायतां कर्तुं प्रयासं करिष्यामि इति। निर्धनः अन्यस्मिन् दिवसे आगतवान्। तदापि हजरतवर्यः पूर्ववत् एव वदत्। अपरस्मिन् दिवसे अपि सः निर्धनः पुनः हजरतसमीपम् आगतवान्। तदा हजरतः तस्मै निर्धनाय स्वीयाम् एकां पादुकाम् अयच्छत्। पादुकामात्रस्य प्राप्य सः निर्धनः महत् नैराश्यं प्राप्नोत्। निराशः सः व्यथाम् अनुभवन् मार्गे गच्छन् आसीत्। अत्रान्तरे अमीर् खुसरः अभिमुखम् आगतः। अमीर् खुसरेण अनुभवः प्राप्तः यत् कस्माच्चित् स्थानात् सुगन्धः आगच्छति इति। सः परितः अवलोकितवान्। तावता तेन सह निर्धनः दृष्टः। सः तं निर्धनं पृष्टवान्, आर्य, भवान् कुतः आगच्छति? सः निर्धनः सर्वं निवेद्य विषादेन अकथयत्, इदानीं मम समीपे हजरतमहोदयस्य पादुका अस्ति। अहम् अनया किं करिष्यामि? अमीर् खुसरः तां पादुकां ततः स्वीकृत्य मस्तकेन तां भक्त्या स्पृष्ट्वा स्वीयान् उष्ट्रान् प्रभूतं धनं च तस्मै दत्तवान्। सः निर्धनः तस्मै धनिकाय धन्यवादान् समर्प्य ततः निर्गतवान्। तत्पश्चात् अमीर् खुसरः तां पादुकां नीत्वा हजरतमहोदयस्य चरणयोः पुरतः स्थापितवान्। हजरतः अपृच्छत्, त्वम् एतां पादुकां कथं प्राप्तवान्? एषा प्राप्ता यत् तस्य प्रतिफलरूपेण तस्मै निर्धनाय व्यया किं दत्तम् इति। अमीर् खुसरः प्रवृत्तं सर्वम् अकथयत्। अमीर् खुसरस्य उत्कृष्टं स्नेहं दृष्ट्वा सन्तुष्टान्तरङ्गः गद्गदकण्ठः हजरतवर्यः अवदत्, मरणानन्तरं तव शवस्थानं मम शवस्थानस्य पार्श्वे एव भवतु इति।